नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। पश्चिमेष्या राष्ट्रेषु स्थितेषु अमेरिका सैनिककेन्द्रेषु इरान् राष्ट्रेण कृतेषु व्योमाक्रमणेषु 80 कोटि डॉलर रूप्यकाणां नष्टाः समापन्नाः इति वार्ता। युद्धारम्भे इरान् राष्ट्रेण कृते आक्रमणे एव ईदृशः नाशः रेखाङ्कितः अस्ति। जोर्दान् UAE राष्ट्रेषु स्थितेषु अमेरिका राष्ट्रेण स्थित व्योमप्रतिरोध उपग्रह आशय विनिमय सैनिक सङ्केतेषु एव आक्रमणानि अजायन्त। पश्चिमेष्या राष्ट्रेषु US व्योमसेना सङ्केतेषु दशोत्तर-300 दशलक्षं डॉलर मूल्यानां स्थावराणां नष्टाः अभवन्। कुवैत्, खत्तर्, सौदी अरेबिया राष्ट्रेषु अपि भीमाकाराः नष्टाः रेखाङ्किताः सन्ति। युद्धारम्भात् परम् अमेरिका सैन्यस्य 13 सैनिकाः विनष्टाः सन्ति। भारतराष्ट्रे जनायत्तरूपेण चिदं प्रधानमन्त्रिणं श्री नरेन्द्रमोदी महोदयं प्रति बहवः पुरस्काराः समागच्छन्ति। सिक्किं राज्य मुख्यमन्त्रिणं पवनकुमार चालिङ्ग् महोदयं विरुद्ध्य एव श्री नरेन्द्रमोदी ईदृशी बहुमतिः प्राप्तवान् अस्ति। भारतराष्ट्रे गुजरात् राज्ये च सर्वकारनेता इति रूपेण सः 31-900 दिनानि पूर्तीकृत्य ईदृश पदे आरोहति स्म। भारतस्वातन्त्र्यलब्धि दिनात् परं लब्धजन्म प्रधानमन्त्री भवत्ययम्। राष्ट्रीयराजनैतिके प्रवेशनात् पूर्वं 13 वर्षान् यावत् सः गुजरात् राज्यम् अनयत्। स्वस्य यूट्यूब् नालिकाद्वारा 30 दशलक्षं ग्राहकाः, इन्स्टाग्राम् नालिकाद्वारा 100 दशलक्षं ग्राहकाः, एक्स् नालिकाद्वारा 1.1 दशलक्षं ग्राहकाः इति अपूर्वबहुमतीनां जेता भवति अयं महाशयः। धन्यवादः।